हरिः ॐ आनो भद्राः क्रतवो जन्तु विश्वतो दभ्रासो अपरीतास उद्विदः देवानो जथा सदमिद्वृदे तत्पिताद्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्याजुवम् ॐ श्रीमन्महागणाधिपतये नमः। अपने इष्ट देवता को याद करके नमस्कार करिए। ॐ इष्ट देवताभ्यो नमः। वशिष्ठ गोत्रोत्पन्नस्य अरुण भ्राता इति यजमानस्य दोडिया अवंतगधारी विठ्ठलदासी भ्राता शर्मणः पुत्र स्वयं यजमानः तस्य पुत्र्याः तथा च दशमग्रहेण सह जामात्रा सह अद्य षष्ठे दिवसे उषः काले ब्राह्मणैः सह सम्मिल्य दुर्गादेव्याः श्रीलक्ष्मीनारायणस्य षोडशोपचार पूजनम् अहं करिष्ये तन्मे मनः शिवसंकल्पमस्तु। Yeah.
Yeah.